संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हम सर्वनाम शब्दों का अभ्यास कर रहे थे। इस पाठ में भी उसी का अनुवर्तन करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। वयं पूर्वतन पाठे सर्वनाम्नः अभ्यासं कुर्वन्तः आस्म। तद् शब्दस्य, एतद् शब्दस्य, किं शब्दस्य त्रिषु लिङ्गेषु अपि सर्वाणि रूपाणि ज्ञातवन्तः। तेषां प्रयोगः कथं करणीयः इत्यपि अंशं ज्ञातवन्तः। इदानीम् अस्मिन् पाठे अस्मत् शब्दस्य रूपाणि कथं भवन्ति इति जानीमः। अत्र अस्मत् शब्दस्य सप्तसु विभक्तिषु रूपाणि सन्ति। प्रथमं रूपाणि किञ्चित् पठामः। अहम्, आवां, वयं। वदन्तु। समीचीनं। भवन्तः एतानि रूपाणि जानन्ति एव। भगिनी, मह्यं मे इति रूपद्वयम् अस्ति खलु? आम्, सत्यं। कासुचित् विभक्तिषु रूपद्वयम् अस्ति। परम् इदानीम् एकस्य रूपस्य अभ्यासं कुर्मः। का विभक्तिः कुत्र प्रयोक्तव्या इति भवन्तः जानन्ति एव। इदानीम् अस्य शब्दस्य यस्याः कस्याः विभक्तेः रूपं स्वीकृत्य वाक्यानि रचयन्तु। यथा छात्रः माम् आह्वयति। अहं छात्रान् पाठयामि। अस्मभ्यं मोदकानि शिक्षकः यच्छति। मयि दुर्गुणाः न सन्ति। एवं भिन्न भिन्न रूपाणि उपयुज्य भवन्तः वाक्यानि रचयन्तु। भवान् वदतु। वयं प्रतिदिनं पाठशालां गच्छामः। मम विद्यापीठे संस्कृतभाषां पाठयन्ति। मम विद्यापीठे। पुनः वदतु। मम विद्यापीठे संस्कृतभाषां पाठयन्ति। उत्तमम्। आवां छात्रौ। आवां कार्यालयं गच्छावः। अस्मभ्यां पाठः रोचते। अस्माकं विद्यापीठे अनेकानि पुस्तकानि सन्ति। उत्तमम्। शिक्षकाः अस्मान् उद्दिश्य पाठयन्ति। शिक्षिका मां पृच्छति। अस्मासु शिक्षिका स्निह्यन्ति। अस्मासु शिक्षकाः स्निह्यन्ति। अस्मासु शिक्षकाः स्निह्यन्ति। अस्माकं विद्यापीठे अनेके पंडिताः सन्ति। मम गृहं बेंगळूरुनगरे वर्तते। आवयोः मैत्री अधिका। उत्तमम्। आवां मृगालयं प्रति गच्छावः। सः अस्माभिः सह क्रीडति। मह्यं मोदका रोचन्ते। मह्यं मोदकानि रोचन्ते। मह्यं मोदकानि रोचन्ते। समीचीनम्। वयं देवालयं गच्छामः। मयि सद्गुणाः वर्तन्ते। मया सह कोऽपि न क्रीडति। अस्मत्
यह भी एक सर्वनाम शब्द है। इसका सातों विभक्तियों में प्रयोग अब आप जान गए होंगे। इदानीं युष्मद् शब्दस्य रूपाणि कीदृशानि भवन्ति? एकवारं पठामः। अत्र पत्रकम् अस्ति। पत्रकस्य साहाय्येन भवन्तः एतानि रूपाणि पठन्तु। त्वं, युवां, यूयम्। समीचीनम्। इदानीम् एतेषां रूपाणां प्रयोगः कथं करणीयः इति कानिचन वाक्यानि उक्त्वा अभ्यासं कुर्मः। भवान् वदतु। युष्माकं किम् आवश्यकम्? युवयोः मैत्री कीदृशी? त्वाम् इदानीम् अध्यापकाः दण्डयन्ति। त्वं पाठशालां गच्छसि? अहं युष्मान् अभिनन्दामि। पुनः वदतु। अहं युष्मान् अभिनन्दामि। तव नाम किम्? समीचीनम्। युष्माभिः सह अहं पठितुम् इच्छामि। युष्माकं वासः कुत्र? युवाभ्यां किं रोचते? युष्माकं समीपे कीदृशानि पुस्तकानि सन्ति? तुभ्यं पुस्तकानि यच्छामि। त्वयि कीदृशाः गुणाः वर्तन्ते? यूयं के? यूयं कुत्र गच्छतः? त्वं शिक्षिका वा? समीचीनम्। युष्मत् शब्द के रूपों का भी प्रयोग आप जान गए होंगे। भवान्, भवन्तौ, भवन्तः। समीचीनम्। इदानीं स्त्रीलिङ्गरूपाणि पठामः। यथा भवती, भवत्यौ, भवत्यः। वदन्तु। भवतीः। वदन्तु। भवत शब्द के सातों विभक्तियों के रूपों का प्रयोग भी आपने जान लिया। इदानीं भवन्तः भवत् शब्दस्य पुल्लिङ्गरूपाणि स्त्रीलिङ्गरूपाणि च योजयित्वा वाक्यानि रचयन्तु। यथा भवद्भ्यः विवादः न रोचते। भवतः कः पाठयति? भवतः निवासः कुत्र अस्ति? भवतीं सा आह्वयति। भवतीषु का उत्तमा? एवं भवन्तः वाक्यानि वदन्तु। भवान् वदतु। भवान् मम विद्यापीठम् आगच्छतु। भवता सह अहम् आगच्छामि। भवन्तौ किं वदतः? उत्तमम्। भवती देवालयं दृष्टवती वा?
भवद्भ्यः व्याकरणं रोचते किम्? भवतः विद्यापीठे के पंडिताः शिक्षयन्ति? भवत्याः गृहं कुत्र अस्ति? भवतीभिः सह का आगच्छति? भवतीभ्यः मधुरं यच्छामि। भवती किं खादति? भवत्यै किम् इष्टम्? भवत्यौ कुत्र गच्छतः? भवत्याः पुस्तकम् आं स्वीकरोमि। भवतीः कः निन्दति? भवती च का श्रेष्ठा? भवतीषु का श्रेष्ठा? भवतीषु का श्रेष्ठा? भवत्या सह रमा नागता वा? भवन्तः अस्माकं गृहम् आगच्छन्तु। भवती पाकं कर्तुं जानाति वा? इदानीम् एकम् अभ्यासं कुर्मः। अत्र कानिचन सर्वनामरूपाणि प्रथमाविभक्तौ सन्ति। तेषां रूपाणाम् उचितां विभक्तिं योजयित्वा वाक्यानि रचयन्तु। यथा सः, अहं, सः गच्छति वाक्यमस्ति। अहं, भवान्, भवती, सः, एषः, सा, त्वं, एषा, सः एतया सह गच्छति। वदन्तु। वयं, भवन्तः, यूयं, भवत्यः, इदानीम् अन्यम् एकम् अभ्यासं कुर्मः, यत्र सर्वनामशब्दानां चतुर्थी विभक्तेः उपयोगः करणीयः भवति। यथा जननी अहं मिष्टान्नम् आनयति। जननी मह्यं मिष्टान्नम् आनयति। वदन्तु। तुभ्यं। वदन्तु। समीचीनं। भवान् वदतु। जननी कस्मै मिष्टान्नम् आनयति? जननी मह्यं मिष्टान्नम् आनयति। समीचीनं। भवान् वदतु। जननी शाटिकां कस्मै आनयति? जननी तस्यै शाटिकाम् आनयति। समीचीनं। जननी कस्मै अंकनीम् आनयति? जननी एतस्मै अंकनीम् आनयति। समीचीनं। जननी एतस्मै अंकनीम् आनयति। उत्तमम्। इदानीम् अन्यमेकम् अभ्यासं कुर्मः। अत्रापि चतुर्थी विभक्तेः प्रयोगः अस्ति। त्वम् एतौ वस्त्राणि क्रीणासि। अत्र एताभ्याम् इति योजनीयं। वदन्ति वा?
त्वं समीचीनं। भवान् वदतु, त्वं काभ्यां वस्त्राणि क्रीणासि? त्वम् एताभ्यां वस्त्राणि क्रीणासि। समीचीनं। कस्मै फलं क्रीणासि? त्वं तस्मै फलं क्रीणासि। समीचीनं। कस्यै मालां क्रीणासि? त्वम् एतस्यै मालां क्रीणासि। त्वं काभ्यां लेखन्यौ क्रीणासि? त्वं ताभ्यां लेखन्यौ क्रीणासि। उत्तमम्। इदानीम् एकं सुभाषितं शृणुमः। यथा चतुर्भिः कनकं परीक्ष्यते, यथा चतुर्भिः कनकं परीक्ष्यते, यथा चतुर्भिः कनकं परीक्ष्यते, निघर्षणच्छेदन तापताडनैः, तथा चतुर्भिः पुरुषः परीक्ष्यते, श्रुतेन शीलेन कुलेन कर्मणा, श्रुतेन शीलेन कुलेन कर्मणा, यथा चतुर्भिः कनकं परीक्ष्यते, यथा चतुर्भिः कनकं परीक्ष्यते, निघर्षणच्छेदन तापताडनैः, तथा चतुर्भिः पुरुषः परीक्ष्यते, श्रुतेन शीलेन कुलेन कर्मणा, श्रुतेन शीलेन कुलेन कर्मणा, श्रुतेन शीलेन कुलेन कर्मणा। यत् सुभाषितं वयं श्रुतवन्तः तस्य तात्पर्यम् एवमस्ति। सुवर्णकाराः सुवर्णम् उत्तमम् अस्ति वा न वा इति परीक्षितुं चतुर्भिः प्रकारैः सुवर्णस्य परीक्षां कुर्वन्ति। यथा सम्यक् घर्षणं कृत्वा सुवर्णस्य परीक्षां कुर्वन्ति, खण्डशः कर्तयित्वा तस्य परीक्षां कुर्वन्ति, अग्नौ स्थापयित्वा सम्यक् तापयन्ति, एवं सम्यक् तापयित्वा तापयित्वा सुवर्णस्य परीक्षां कुर्वन्ति, अन्ते च मुद्गरेण ताडयित्वा ताडयित्वा सम्यक् अस्ति वा न वा इति सुवर्णस्य परीक्षां कुर्वन्ति। एवं चतुर्भिः प्रकारैः सुवर्णस्य परीक्षां कुर्वन्ति। एवमेव
पुरुषः कीदृशः अस्ति इति तस्य अपि चतुर्भिः प्रकारैः परीक्षां कुर्वन्ति। यथा पुरुषः किम् अधीतवान् अस्ति, तस्य ज्ञानं कियत् अस्ति इति ज्ञानेन परीक्षां कुर्वन्ति। अनन्तरं च तस्य व्यवहारः कीदृशः अस्ति, कीदृशः स्वभावः तस्मिन् अस्ति इत्यपि परीक्षां कुर्वन्ति। तथैव सः कस्मिन् वंशे जातः इत्यपि परीक्षन्ते। अन्ते च सः कीदृशं कार्यं कृतवान् अस्ति इति कार्यस्य परिशीलनेन तस्य परीक्षां कुर्वन्ति। एवं पुरुषः चतुर्भिः प्रकारैः परीक्ष्यते। सुभाषित का अर्थ: जिस प्रकार शुद्ध सोने की परीक्षा घर्षण, छेदन, ताप और प्रहार द्वारा की जाती है, उसी प्रकार सच्चे मनुष्य की परीक्षा उसके ज्ञान, चरित्र, कुल तथा कार्यों द्वारा की जाती है। पुरातन काले कस्मिंश्चित् आश्रमे अनेके छात्राः विद्याभ्यासं कुर्वन्ति स्म। तेषु राजकुमाराः, मन्त्रिकुमाराः, धनिकपुत्राः, निर्धनपुत्राः सर्वेपि आसन्। सर्वे अपि भेदभावं विना आनन्देन शिक्षणं प्राप्नुवन्ति स्म। वर्षान्ते येषां शिक्षणं समाप्तं भवति, तेषां मातापितरः गुरुकुलम् आगत्य स्वपुत्रान् गृहं नयन्ति स्म। तस्मिन्नपि वर्षे शिक्षणं समाप्तम्। तेषां बालानां मातापितरः गुरुकुलम् आगतवन्तः। ते सर्वे गुरवे यथाशक्ति गुरुदक्षिणां दत्त्वा स्वपुत्रान् गृहं नीतवन्तः। तेषु एकः बालः अतीव निर्धनः आसीत्। तं नेतुं तस्य मातापितरौ अपि न आगतवन्तौ। तस्य समीपे गुरुदक्षिणां दातुं किञ्चिदपि धनं न आसीत्। अतः सः खिन्नः सन् गुरुसमीपं गतवान्। गुरो, मम समीपे किञ्चिदपि धनं नास्ति। अहं गुरुदक्षिणारूपेण किं दास्यामि? अतः इदानीं मया किं करणीयम् इति भवानेव वदतु इति प्रार्थितवान्। गुरुः उक्तवान्, वत्स, गुरुदक्षिणारूपेण धनमेव दातव्यम् इति नास्ति नियमः। यत्र जनानां संस्कारः, शिक्षणं च नास्ति, तत्र गत्वा तान् पाठयतु, तदेव मम गुरुदक्षिणा इति। तथैव करिष्यामि इति शिष्यः उक्त्वा गुरुं नमस्कृत्य गुरुकुलतः प्रस्थितवान्। बहुकालं यावत् स्वाध्याये, तपसि च निरतः अभवत् सः। अनन्तरं सः ऋषिः सञ्जातः। अनन्तरं च विद्यादानाय उचितं स्थलम् अन्विष्य सः गतवान्। गमनसमये सः एकं कुग्रामं दृष्टवान्। तत्रत्याः जनाः तं दृष्ट्वा तदुपरि शिलाखण्डान् क्षेप्तुम् आरब्धवन्तः। ते सर्वे जनाः अत्यन्तरूक्षतया व्यवहरन्तः एतं पीडितवन्तः। असंस्कृतान् तान् जनान् दृष्ट्वा एषः ऋषिः निश्चितवान् यत् मम कार्यार्थम् एतदेव उचितं स्थलम् इति। अनन्तरं तान् जनान् ऋषिः उक्तवान्, भोः सहोदराः, अहमपि भवद्भिः सह निवासं कर्तुम् आगतवान्। अहं भवतां शत्रुः न, भवतामेव सहोदरः इति चिन्त्यताम् इत्यादि प्रकारेण ऋषिः स्नेहेन सम्भाषणम् आरब्धवान्। ऋषेः मधुराणि वचनानि श्रुत्वा ते सर्वे जनाः विस्मिताः। अनन्तरं ते अपि
अत्यन्तप्रीत्या तं स्वागतीकृतवन्तः। ऋषिः अपि तैः सह वासं कृतवान्। प्रीत्या तैः सह एव भोजनं कृतवान्। क्रमशः तेषां सर्वेषां मनांसि जितवान्। ते सर्वे अपि जनाः सुशिक्षिताः अभवन्। तस्य ऋषेः कार्येण ते सर्वे जनाः सन्तुष्टाः। अतः स्वस्य देशस्य नामकरणं तन्नाम्ना एव कर्तुम् इष्टवन्तः। तस्य ऋषेः नाम कम्बुमहर्षिः इति। अतः सः देशः काम्बोडिया इति प्रसिद्धः जातः। कथायाः अर्थः ज्ञातः खलु? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद। Thank you.